इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः अयम् संजय दत्त सतीः। आदौ मुख्य वार्ताः। प्रधानमंत्री मोदी अखिल भारतीय शिक्षा सम्मेलने उक्तवान् यद् राष्ट्रीय शिक्षा नीतेः उद्देश्यं कौशलं शिक्षाञ्च एकविंशशताब्द्याः भावि आवश्यकताः निध्याय योजनं विद्यते। अस्माभिः भारतं नेतृत्व प्रदायकाः निर्मातव्याः। विश्वविद्यालयेषु खेल संस्कृतिरपि समभिवर्धनीया इति। विदेश व्यवहार मंत्री डॉ सुब्रह्मण्यम जयशंकरः G20 इति वैश्विक राष्ट्राणां विदेश मन्त्रणां उपवेशनात् पृथक् चीनदेशीय विदेश मन्त्रणं वांग यी इत्यनेन साकम् अमिलत्। पूर्वी लद्दाखे वास्तविक नियंत्रण सीम्नि समेषां विषयाणां समाधानाय आहूतवान् इति। वैश्विक अवरोधानन्तरं भारतीयार्थव्यवस्था अन्य वैश्विक अर्थव्यवस्थानां तुलनायां सम्यग् स्थितौ विद्यते इति अवोचत् प्रधानमन्त्रिणः आर्थिक परामर्श परिषदः अध्यक्षः डॉ विवेक देवरोयः। कोविड महामार्याः द्विवर्षानन्तरं सऊदी अरब देशे हज यात्रा प्रारब्धा। अपि च विश्व किश्विली दिवसः अद्य आमान्यते। प्रिय श्रोतारः, कोविड महामारी कालः इदानीमपि पूर्णतया न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् एतद्विषये सबलं अवधानं प्रददातु। अधुना मुख्य वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य वाराणस्याम् अखिल भारतीय शिक्षा समागमं समुद्घाटयत्। स्वीय संसदीय क्षेत्रे रुद्राक्ष इत्याख्ये सम्मेलन केन्द्रे शिक्षाविदः सम्बोधयन् उक्तवान् यद् विंशतितमाब्दीया इयम् अभिनव शिक्षानीति व्यापक विचार विमर्शानन्तरं समानीतास्ति। एतस्याः उद्देश्यं शिक्षां संकीर्ण मानसिकतायाः पृथक्कृत्य आधुनिक विचारैः सहयोजनम् अस्ति। सः उक्तवान् यद् राष्ट्रिय शिक्षा नीतेः उद्देश्यं कौशलं शिक्षाञ्च ऐषमः एकविंश शताब्द्याः भावि आवश्यकतानुरूपं योक्तुं विद्यते। प्रधानमन्त्री उक्तवान् यत् नवसन्ततिः नूतना प्रौद्योगिक्या परिप्लाविता विद्यते। प्रधानमन्त्री उक्तवान् यत् अस्माकं महाविद्यालयैः विश्वविद्यालयैः न केवलं उपाधिधारकाः सज्जीकरणीयाः अपितु तादृशाः नेतृत्वप्रदायकाः निर्मातव्याः ये राष्ट्रं प्रगतिपथि अभिवर्धयेयुः। प्रधानमन्त्री सबलं प्रत्यपादयत् यत् शिक्षाप्रणाली तादृशं संसाधनं समुत्पादयेत् यद्धि अभिनव भारतस्य वास्तविक आवश्यकतानुरूपं स्यात्। प्रधानमन्त्री अवोचत् यत् शिक्षाक्षेत्रम् आधारभूतसंरचनायां परिवर्तनपरं कालं सन्धत्ते। श्रीमोदी अब्रवीत् यत् अभिनव शिक्षानीति मातृभाषायां शिक्षितुं मार्गं प्रशस्तीकरोति। अखिल भारतीय शिक्षा समागम विंशतितमाब्द्या अभिनव शिक्षानीतौ चर्चायै मंच प्रदानं करोति। श्रीमोदी एतदपि प्रत्यपादयत् यद् विश्वविद्यालयैः स्वीय परिसरेषु खेल संस्कृतिरपि समभिवर्धनीया। भारतं तेषु क्षेत्रेषु प्रविशति यद्धि यानि क्षेत्राणि पूर्वं दुर्गम मार्गत्वेन उच्यन्ते स्म। प्रधानमन्त्री एतदपि प्रत्यपादयत् यद् भारतं विश्वस्य तीव्रतम अर्थव्यवस्थासु अन्यतमा अर्थव्यवस्था विद्यते। सः सबलं प्रत्यपादयत् यद् भारतं विश्वस्य तृतीय नूतनोद्यमतन्त्रं संवृत्तम्। इतः प्राक् केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः अपि प्रत्यपादयत् यद् अभिनव शिक्षानीतिः छात्रेषु तार्किकम् आलोचनात्मकं चिन्तनं समुत्पादयति अथ च भारतस्य यौवनस्सु राष्ट्रवाद भावनां सबलीकरोति इति। विदेश व्यवहार मंत्री डॉ सुब्रह्मण्यम जयशंकरः चीन विदेश मंत्रणं श्री वांग यी इत्यनेन सह मेलनं कृतवान्। अस्मिन् अवसरे सः लद्दाखस्य पूर्वभागे वास्तविक नियंत्रण सीम्नि संबंधित विलंबित विचाराणां समाधानं कर्तुं समाहूतवान् इति।
इण्डोनेशिया देशस्य बाली नगरे अद्य श्री जयशंकरः वांग यी इत्यनेन सह वार्तालापे अवदत् यत् सीमावर्ति क्षेत्रेषु शान्ति स्थापनाय अन्येभ्यः क्षेत्रेभ्यः सैनिकानां निर्गमनम् आवश्यकमिति। प्रधानमन्त्रिणः आर्थिक परामर्श परिषदः अध्यक्षः डॉ विवेक देवरॉयः अवोचत् यत् वैश्विक अवरोधानन्तरमपि भारतीयार्थव्यवस्थायाः स्थितिः अन्यदेशाणां तुलनायां परिष्कृता अस्ति। डॉ देवरॉयः प्रत्यपादयत् यत् कोविड संक्रमणं समेत्य अन्य वैश्विक अवरोधानन्तरमपि भारतीयार्थव्यवस्था सम्यगस्थितौ विद्यते। अवधेयास्पदं वर्तते यत् आकाशवाण्याः विशेष साक्षात्कारक्रमे डॉ देवरॉयः अवोचत् यत् अन्य राष्ट्राणां तुलनायां भारतस्य वृद्धिमिति अधिका अस्ति। अयं साक्षात्कारः आकाशवाण्या समाचार सेवा प्रभागान्तर्गतं स्पॉटलाइट इत्याख्ये कार्यक्रमे अद्य सपादनववादने एफएम गोल्ड प्रसारणवाहिन्या प्रसारयिष्यते। अयं कार्यक्रमः आकाशवाण्याः यूट्यूब वाहिनीषु एआईआर ऑफिशियल इति तन्त्रांशे अपि उपलब्धो भविष्यति। प्रिय श्रोतारः, वार्ता संस्करणमिदं आकाशवाण्याः प्रसार्यते। भवन्तः एआईआर इति चलदूरभाषीय तन्त्रांशे अपि एतत् वार्ता संस्करणं श्रोतुं शक्नुवन्ति। सऊदी अरब देशे पञ्चदिनानां वार्षिक हज यात्रा समारब्धा अस्ति। सम्पूर्ण विश्वतः प्रायः 10 लक्ष परिमिताः हज यात्रिणः अद्य मक्का नगरं गत्वा मीना नगरे सम्मिलिताः सन्ति। अस्मिन् वर्षे भारतात् 970,000+ हज यात्रिणः सम्मिलिताः सन्ति। विगतवर्षे कोरोना महामार्याः कारणेन वार्षिक हज यात्रायां केवलं सऊदी अरब देशस्य यात्रिणः एव सम्मिलिताः आसन्। अधुना वैश्विक जनेभ्यः इयं प्रारब्धा इति। अद्य सम्पूर्णे विश्वे विश्व किश्वाहिली भाषा दिवसः आचर्यते। यूनेस्को इत्यस्य सदस्य देशानां घोषणायाः अनन्तरं जुलाई मासस्य 7वें दिनांके अयं भाषा दिवसः आचर्यते। इयं किश्वाहिली भाषा अफ्रीका देशस्य बहुनां जनानां वार्तालापीय भाषा अस्ति। न केवलं वार्तालापीय भाषा इयम् अपितु विभिन्न अफ्रीका देशानां एकमात्रं आधिकारिक भाषा अपि अस्ति। गृहमन्त्री अमितशाह रामानुजाचार्य संवादमाध्यमेन जम्मू कश्मीरस्य श्रीनगरे स्वामी रामानुजाचार्यस्य प्रतिमायाः स्टैच्यू ऑफ पीस इत्यस्याः अनावरणं कृतवान्। अस्मिन् अवसरे तेन उक्तं यत् यदा यदा आवश्यकता संजाता तदा तदा संतः समाजस्य मार्गदर्शनं कुर्वन्ति। स्वामी रामानुजाचार्यः वैदिक दार्शनिक क्षेत्रस्य समाजस्य च परिष्कारकृतः आसीत्। आचार्यः सम्पूर्ण भारतस्य यात्रां कृतवान् अथ च समानतायाः सामाजिक न्यायस्य च सिद्धान्तोपरि कार्यं कृतवान् इति। अद्य इण्डोनेशिया देशस्य बाली नगरे G20 देशानां विदेशमन्त्रिणां सम्मेलनस्य आरम्भः भवति। सम्मेलनं दिनद्वयं यावत् प्रचलति। सम्मेलनस्य विषयः अस्ति यद् अधिक शान्तिपूर्ण स्थिर समृद्ध विश्वस्य निर्माणम्। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः G20 विदेशमन्त्रिणां सम्मेलने भारतस्य प्रतिनिधित्वं करोति। केरले षष्ठमः उपराष्ट्रिय कोलम्बो सुरक्षा सम्मेलनस्य सुरक्षा परामर्शस्तरीयम् उपवेशनम् अधुना केरलराज्यस्य कोच्यां प्रचलति। 7 सदस्याणां भारतीय प्रतिनिधि मण्डलस्य नेतृत्वं उपराष्ट्रिय सुरक्षा परामर्शकः विक्रममिश्री करोति। भारतं समेत्य मालदीव मॉरिशस श्रीलंका देशीयं प्रतिनिधिमण्डलमपि अस्मिन् सम्मेलने सहभागं कुर्वन्ति। अवधेयास्पदं वर्तते यत् उपवेशनेऽस्मिन् पर्यवेक्षकत्वेन बांग्लादेश सेशेल्स देशयोः प्रतिनिधयः सहभागं कुर्वन्ति। उद्घाटनसत्रे प्रतिनिधिभिः सदस्य देशाणां मध्ये सामुद्रिक सुरक्षा सुरक्षा आतंकवादस्य प्रतिकारः कट्टरपन्थ तस्करणं संघटित अपराधस्य प्रतिकारः
अन्यविषयान् समेत्य महत्वपूर्णविषयः चर्चितः इति वार्ताः।